तर्हि प्रार्थना आरभ्यताम्। माँ भारत्याः सरस्वतीदेव्याः स्तुतिः। पीयूषः महोदय आरभ्यताम्। भारत्याः सरस्वतीदेव्याः स्तुतिः। गौरव महोदय स्वागतम्। धन्यवाद महोदय। जी सर्वेभ्यो नमो नमः। पीयूषः गास्यति अथवा अन्यं वदामि? एकनिमेषः। पीयूषः या कुन्देन्दुतुषारहारधरा या शुभ्रवस्त्रावृता या वीणावरदण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्मविचारसार परमा मात्यां जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहाम् हस्ते स्फटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। शोभनं। वस्तुपरिचयः तु जातः एव। अग्रे चलामः। अत्र बालकाः एकत्र एतदपि जातं, किन्तु हिन्दीभाषया किं भवति, कः वक्तुं शक्यते? बालकाः एकत्र सर्वे जानन्ति? पीयूषः वदतु, बालकाः एकत्र हिन्दीभाषया कः अर्थः? पीयूषः वर्तते? महोदय हाँ, कथ्यतां। बालकाः एकत्र हिंदी भाषया कः अर्थः? बालक एक जगह है ना? और बालिकाः एकत्र। हाँ, एक बालक यहाँ पर एकत्र है। हाँ, यहाँ पर तो नहीं होगा। बालक एक जगह है ना? बालिकाः एकत्र किं भवति? वदतु, कथं मौनी तिष्ठति? मन्ये ध्वनिः न आगच्छति। पीयूषः अस्तु, तर्हि अग्रे चलामः। अत्र तत्र कुत्र अन्यत्र सर्वत्र एकत्र।
अस्य पाठः जातः ह्यः। अद्य मम ध्वनिः आगच्छति न? सम्यक् प्रकारेण नागच्छति महोदय। सम्यक् प्रकारेण न आगच्छति, यतोहि अद्य वृष्टिर्भवति, वायुः अपि बहु वेगेन प्रवहति, अत एव मन्ये ध्वनिः न आगच्छति। तथापि प्रयासः करणीयः। आम्। सः इत्युक्ते वः। अद्य षष्ठी विभक्तेः अद्य पाठो भविष्यति। तर्हि षष्ठीविभक्त्याः कथं प्रयोगः करणीयः तत् वयं जानीमः। शः इत्युक्ते किं भवति? कोऽपि जानाति? शः इत्युक्ते तूष्णीं मा तिष्ठ वदन्तु। यदि उपवासः वर्तते, मौनी अमावस्या वर्तते, तर्हि येषां मौनी अमावस्या वर्तते ते मौनिनः तिष्ठन्तु, अन्ये वदन्तु। यतोहि अद्य मौनी अमावस्या तु नास्ति मन्ये। किं देवेशः? नास्ति महोदय। अद्य तिथिः वर्तते। का तिथिः वर्तते अद्य? मन्ये अहमपि न जानामि। षष्ठी तिथिः एव वर्तते, एवं गणयतु, यतोहि षष्ठी विभक्त्याः पाठः भवति। तर्हि अष्टमी तिथि अद्य अस्ति। सप्तमी अस्ति। सप्तमी तिथि अस्तु। सप्तमी उपरान्त अष्टमी अस्ति। बहु शोभनं, बहु शोभनं। तर्हि षष्ठी विभक्त्याः काचित् चिह्नानि भवन्ति। यदि हिंदी भाषया वयं प्रयोगं कुर्मः, कः जानाति? षष्ठी विभक्ति के जो चिन्ह हैं, कारक चिन्हानि, कौन कौन जानता है? कोई एक बोलो। जैसे का, के, की और रा, रे, री, ऐसा हम लोग प्रयोग करते हैं। तो सह यानी वह और तस्य यानी उसका। तो का प्रयोग हो गया उसका। कह यानी कौन, कस्य यानी किसका। षष्ठी विभक्ति का प्रयोग है, बहुत ही सरल प्रयोग है, सभी को जानना चाहिए। सह गणेशः, सह गणेशः, कः गणेशः? सर्वे वदन्तु। शः गणेशः। शः गणेशः। षष्ठी विभक्त्याः अत्र प्रयोगः यदा विधीयते तदा का, के, की, रा, रे, री, उनका, उनके, उनकी, ऐसा भी प्रयोग होता है। तो तस्य पिता शिवः, तस्य पिता शिवः अर्थात उनके पिता शिव हैं। तस्य पिता शिवः। कस्य पिता शिवः? गणेशस्य पिता शिवः। गणेशस्य पिता शिवः अथवा तस्य पिता शिवः। सम्यक्। कस्य अधः वर्तते कः, कस्य। तस्य माता पार्वती। कस्य माता पार्वती? तस्य माता पार्वती। तस्य माता पार्वती। बहु शोभनम्। यतोहि तस्य कस्य शब्दस्य अत्र प्रयोगः भवति, अतएव तस्य कस्य एव प्रयोगः कर्तव्यः। एतयोः शब्दयोः प्रयोगः कर्तव्यः। गणेशस्य अपि सम्यक् अस्ति। गणेशस्य षष्ठी विभक्तौ किं भवति? गणेशस्य। तथापि तस्य कस्य इति प्रयोगः कर्तव्यः। कस्य माता पार्वती?
गणेशस्य माता पार्वती। अस्तु। तस्य अग्रजः कार्तिकेयः। कस्य अग्रजः कार्तिकेयः? गणेशस्य अग्रजः गणेशस्य अग्रजः कार्तिकेयः अथवा तस्य। गणेशस्य तु चर्चा भवति एव अत्र। तर्हि सर्वे एवं जानन्तु यत् तस्य अर्थात् गणेशस्य। गणेशस्य अग्रजः कार्तिकेयः। तस्य कस्य? पुल्लिङ्गे भवति तस्य कस्य। स्त्रीलिङ्गे किं भवति? शः इत्युक्ते स्त्रीलिङ्गे किं भवति? सा। सा अर्थात वह, तस्याः अर्थात उसका, उसकी, उसके, उनके इत्यादि प्रयोग होता है, जिसमें भी का, के, की, रा, रे, री इत्यादि कारक चिन्ह होते हैं। जैसे सा रचना। सा का सा रचना। सा रचना तस्याः पतिः मुकेशः। कस्याः पतिः मुकेशः? तस्याः पतिः मुकेशः। तस्याः पतिः मुकेशः। शीघ्रं शीघ्रं वदन्तु, एवं चिन्तयन्तु न अधिकम्। तस्याः पुत्री अनया। कस्याः पुत्री अनया? तस्याः पुत्री अनया। बहुशोभनं। तस्याः पुत्री अनया। पश्यतु अत्र कस्याः, कः कस्याः एवं वर्तते। का कस्याः। का यानी आशीषः। कस्याः। का शब्दस्य कः अर्थः? आशीषा वदिष्यति। का शब्दस्य कः अर्थः? कौन। कः अर्थात कौन। कस्याः अर्थात कस्याः किसका। ठीक है, बहुत सम्यक। कस्याः तो तस्याः पुत्रः अध्यात्मः। कस्याः पुत्रः अध्यात्मः? तस्याः पुत्रः अध्यात्मः। बहुशोभनं। तर्हि तस्याः कस्याः स्पष्टं वर्तते। अस्तु। रचना हाँ, रचना अपि स्पष्टं दृश्यते। शोभनम्। अग्रे चलामः। षष्ठी विभक्ति पुनः पश्यन्तु। रामस्य। राम शब्द रूपस्य षष्ठी विभक्तौ किं भवति? रामस्य। रामस्य इति भवति न? तर्हि आं महोदय। रामस्य पिता दशरथः। कः अर्थः अस्य वाक्यस्य? इसका अर्थ क्या है? कौन बताएगा? राम के पिता दशरथ। राम के पिता दशरथ। राम के पिता दशरथ। इसमें कहीं चिन्ह आया है? का, के, की कहाँ पे आया है? रामस्य। इससे हमको क्या पता चला? षष्ठी विभक्ति किसमें है? षष्ठी विभक्ति राम में है, पिता में नहीं है, दशरथ में नहीं है। तो जिसमें षष्ठी विभक्ति का चिन्ह होगा उसी में षष्ठी विभक्ति आपको लगाना है। अगर यहाँ पे
रामस्य के स्थान पे होता कृष्ण के पिता, तो क्या लगाते? कृष्णस्य कृष्णस्य वासुदेव। कृष्णस्य पिता वासुदेव। शोभनम। अगर यहां पे गणेश होता, गणेशस्य पिता शंकरः। गणेशस्य पिता शंकरः। शोभनम। लवः लवस्य पिता रामः। लवस्य पिता रामः। सर्वे वदन्तु। अर्जुनः अर्जुनस्य पिता पांडवः। अर्जुनस्य पिता पांडवः। मेघनादः पांडु। मेघनादस्य पिता रावणः। मेघनादस्य षष्ठी विभक्तौ। सम्यक्। पुनः षष्ठी विभक्त्याः एव पाठः अभ्यासः कुर्वन्तु। माधवः, यः न उक्तवान्, या न उक्तवती सा एव सम्प्रति वदिष्यति। माधवः षष्ठी विभक्तौ किं भवति? माधवस्य। राजसः, शीघ्रं। राजसस्य। समर्थः। सर्वे वदन्तु, सर्वे वदन्तु। अर्णवः। राजेश्वरः। राजेश्वरस्य। शोभनम्। अत्र पश्यन्तु। रामस्य पिता दशरथः। पुनः अभ्यासः भविष्यति। एका वा पठतां किं गुञ्जन्? आं महोदय। हाँ, पठतु। रामस्य पिता दशरथः, कृष्णस्य पिता वासुदेवः, गणेशस्य पिता शिवः, लवस्य पिता रामः, अर्जुनस्य पिता पाण्डुराजः, मेघनाथस्य पिता रावणः। नादः वर्तते। मेघनादस्य। सम्यक्। रावणः। इतोपि का न पठितवती सम्प्रति यावत्? साधना। नामोच्चारणं करोतु एकैकस्य। अस्तु। प्रवीणः। पठामि महोदय। हाँ, पठतु। रामस्य पिता दशरथः, कृष्णस्य पिता वसुदेवः, गणेशस्य पिता शिवः, लवस्य पिता रामः, अर्जुनस्य पिता पाण्डुराजः। मेघनादस्य पिता रावणः। नाद इति एवं पठ्यताम्। अग्रे कः पठिष्यति? साधना। आं महोदय। कः पठिष्यति? ज्योति। आं महोदय। रामस्य पिता दशरथः। हाँ, अत्र ज्योति। कृष्णस्य पिता वासुदेवः। तिष्ठ। आं महोदय। हाँ, उपरि पश्यतु। अत्र वर्तते पुत्रः। किं वर्तते? दशरथस्य पुत्रः रामः। दशरथस्य पुत्रः रामः। हाँ, तर्हि अत्र एवं अस्ति। एवं। हाँ, सम्यक्। दशरथस्य पुत्रः रामः, वासुदेवस्य पुत्रः कृष्णः, शिवस्य पुत्रः गणेशः,
रामस्य पुत्र लवः पाण्डुराजस्य पुत्रः अर्जुनः। इतोपि रावणस्य पुत्रः मेघनाथः। हाँ, रावण दृश्यते न? मेघनादः। मेघनादः। रावणस्य पुत्रः मेघनादः। ठीक है, चलो और कौन पढ़ेगा? नाम वदतु साधना। का वा पठिष्यति? पुनः एक बार। लक्ष्मी। लक्ष्मी। दशरथस्य पुत्रः रामः वसुदेवस्य पुत्रः कृष्णः शिवस्य पुत्रः गणेशः रामस्य पुत्रः लवः पाण्डुराजस्य पुत्रः अर्जुनः रावणस्य पुत्रः मेघनादः। इतोपि कः पठिष्यति? एकवारं पुनः साधना। नाम? मुकेश नाम्ना कश्चन नवीनः बालकः अस्ति। अस्तु, पठ्यतां मुकेशः। कोमल। तर्हि कोमल एव पठतु। यदि मुकेशः न पठिष्यति तर्हि कोमल एव पठतु। महोदय। दशरथस्य पुत्रः रामः वासुदेवस्य पुत्रः कृष्णः शिवस्य पुत्रः गणेशः रामस्य पुत्रः लवः पाण्डुराजस्य पुत्रः अर्जुनः रावणस्य पुत्रः मेघनाथः। बहु सम्यक्। सम्प्रति षष्ठीविभक्त्याः किञ्चित् ज्ञानं भवति। किं? षष्ठीविभक्तौ किं भवति? पुनः अत्र अभ्यासः वर्तते। यथा पश्यन्तु, पंचतंत्र नामकं तत्र पुस्तकं वर्तते। पंचतंत्रस्य लेखकः विष्णुशर्मा। तर्हि पंचतंत्र षष्ठीविभक्तौ किं भवति? पंचतंत्रस्य गोदानं किं भविष्यति? अहं न जानामि। महाभाष्यं। गोदानस्य लेखकः किं भविष्यति? प्रेमचन्द्र। हाँ, बहु सम्यक्। महाभाष्यं षष्ठीविभक्तौ किं भविष्यति? शीघ्रं। महाभाष्यस्य। बहु सम्यक्। महाभारतं किं भविष्यति? महाभारतस्य। सर्वे न वदन्ति, सर्वे इतस्ततः पश्यन्ति। कः वदिष्यति? सम्प्रति तु भोजनस्य एव समयः नास्ति, तथापि सर्वे मुखं न उद्घाटयन्ति। ताम्बूलं खादन्ति किम्? महाभारतस्य। सर्वे ताम्बूलं। महाभारतस्य। हाँ, बहु सम्यक्। आशीषा ताम्बूलं न खादति, गुञ्जन अपि न खादति, साधना अपि न खादति। महाभारतस्य लेखकः व्यासः। सम्यक्। रामायणं। रामायणस्य। लेखकः वाल्मीकिः। मेघदूतं। मेघदूतस्य। लेखकः कालिदासः। हाँ, बहु सम्यक्। पुनः एकवारं, कः न पठितवान्? साधना नामोच्चारणं करणीयम्। देवेशः।
पठतु भो देवेशः, पठतु। आम् आं महोदय। पञ्चतन्त्रस्य लेखकः विष्णुशर्मा, गोदानस्य लेखकः प्रेमचन्द्रः, महाभाष्यस्य लेखकः पतञ्जलिः, महाभारतस्य लेखकः व्यासः, रामायणस्य लेखकः वाल्मीकिः, मेघदूतस्य लेखकः कालिदासः। इतोपि कः पठिष्यति? पुनः एकवारं। श्वेता। हाँ। श्वेता पठ्यताम्। महोदय नीचे कितने? पंचतंत्रस्य लेखकः विष्णु शर्मा, गोदानस्य लेखकः प्रेमचन्द्रः, महाभाष्यस्य लेखकः पतञ्जलिः, महाभारतस्य लेखकः व्यासः, रामायणस्य लेखकः वाल्मीकिः, मेघदूतस्य लेखकः कालिदासः। बहु सम्यक्। रामायणस्य, बहु सम्यक्। अत्र स्त्रीलिङ्गे किं भवति? षष्ठी विभक्तौ उमा शब्दः वर्तते, लता शब्दवत् उमायाः उमायाः उमायाः, बहु शोभनम्। सीता का, सीता सीतायाः, सुभद्रा का, सुभद्रायाः, भद्रायाः, कौसल्या का, कौशल्यायाः, अहिल्या का, अहल्यायाः, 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 सत्यभामा का, सत्यभामायाः, सत्यभामायाः। शोभनम्। तर्हि सर्वे तु जानन्ति एव। कः पठिष्यति? साधना। आं महोदय, अहम् अवशिष्टः अस्मि। हाँ, पठतु। महोदय, जिसका लिखा हुआ नहीं है उसे पढ़ना है इधर का। हाँ, यथा उमायाः पतिः शिवः, सीतायाः पतिः कः? रामः। रामः। सुभद्रायाः पतिः कः? अर्जुनः। अर्जुनः। शोभनम्। कौशल्यायाः पतिः कः? दशरथः। दशरथः। अहल्यायाः पतिः कः? महर्षि गौतमः। महर्षि गौतमः। बहु सम्यक्। अत्र अस्माकं तत्र इतिहासपुराणादीनाम् अपि परिचयः जायते। अहल्यायाः पतिः कः? महर्षि गौतमः। महर्षि गौतमः। सत्यभामायाः पतिः श्रीकृष्णः। श्रीकृष्णः। एवमेव पठतु। पुनः एकवारं साधने। आं महोदय। उमायाः पति शिवः, सीतायाः पति रामः, सुभद्रायाः पति अर्जुनः, कौशल्यायाः पति दशरथः, अहल्यायाः पति महर्षि गौतमः, सत्यभामायाः पति श्रीकृष्णः। हाँ, किन्तु साधने भवती यत् पठति किञ्चित् उच्चारणं सम्यक् क्रियतां। पुनः एकवारं। किं लिखितं वर्तते? किं? हाँ, पति शब्दस्य उच्चारणं, नहीं, पति शब्दस्य उच्चारणं करोतु। पति।
महोदय ध्वनि न आयाति। ध्वनि न आयाति। तर्हि यथा पतिः विसर्गः इति योजनीयं। पतिः उमायाः अस्तु पतिः। अस्तु हाँ, स्पष्टं भवतु। उमायाः पतिः शिवः, सीतायाः पतिः रामः, सुभद्रायाः पतिः अर्जुनः, कौशल्यायाः पतिः दशरथः। अग्रे सारयतु। अग्रे तु अस्ति एव। अहल्यायाः पतिः महर्षि गौतम, सत्यभामायाः पतिः श्रीकृष्णः। शोभनम्। अग्रे कः पठिष्यति? शीला, रचना, कल्पना, अर्चना, उज्ज्वला, वरदा। केवलमेव शीलायाः पतिः तु अहं न जानामि। ध्वनि सम्यक् न। हाँ, तर्हि अस्य षष्ठी विभक्तौ किं रूपं भवति? एतदेव केवलं वक्तव्यं। वदन्तु। शीलायाः कल्पनायाः अर्चनायाः। साधने। आं महोदय। हाँ, अन्या का वदन् वर्तते सा एव वदतु। अस्तु महोदय। हाँ। अहं न शृणोमि। हाँ, पठताम्। गुञ्जन पठतु। आम्। शीलायाः, रचनायाः, कल्पनायाः, अर्चनायाः, उज्ज्वलायाः। इतोपि वरदायाः। वरदा दृश्यते खलु? वरदायाः। वरदायाः। अस्तु, अग्रे चलामः। पुनः कः न पठितवान् सम्प्रति यावत्? कोमल। सर्वे पठितवन्तः महोदय। हाँ, कोमल पठतु। ज्योति पठिष्यति किम्? आं महोदय। उमायाय पति शिवा, सीतायाय पति रामा, सुभद्रायाय पति अर्जुना, कौसल्यायाय पति दशरथा। अग्रे अहल्याय पति गौतमा, सत्यभामायाय पति कृष्ण। तर्हि अत्र ज्योति न उमायाः एवं। हाँ, उमायाः याः। बहु शोभनं। सीतायाः। मुखम् उद्घाटयतु। मुखे किमपि अस्ति किम्? आं महोदय। किम् अस्ति? सीतायाः। शोभनं। सुभद्रा। सीतायाः। याः। हाँ, एवं याः एवं वदतु। हाँ, कौसल्याः। नहीं, कौसल्यायाः। हाँ, पुनः एक बार। कौशल्यायाः। शोभनम्। अहल्यायाः। याः। सत्यभामा। सत्यभामायाः। हाँ, शोभनम्। पुनः एक बारं कोमल पठिष्यति। स्क्रीन न दृश्यते।
सम्प्रति न दृश्यते। न दृश्यते। तर्हि दृश्यते महोदय। यदि दृश्यते तर्हि गुञ्जन एव पठतु। आं महोदय। उमायाः पतिः शिवा, सीतायाः पतिः रामः, सुभद्रायाः पतिः अर्जुना, कौशल्याः पतिः दशरथः। अग्रे महोदय। अहल्यायाः पतिः गौतमः, सत्यभामायाः पतिः कृष्णः। अस्तु। सीतायाः, सुभद्रायाः, कौशल्यायाः, अहल्यायाः, सत्यभामायाः एवं पतिः अर्जुनः। विसर्गस्य उच्चारणं किञ्चित् स्पष्टं भवेत्। पुनः शिवस्य पत्नी उमा। हाँ, कः पठिष्यति? रामस्य पत्नी सीता, अर्जुनस्य पत्नी सुभद्रा, दशरथस्य पत्नी कौशल्या, गौतमस्य पत्नी अहल्या, कृष्णस्य पत्नी सत्यभामा। शोभनम्। इतोपि पीयूषः अथवा अन्यः कोऽपि वर्तते? पीयूषः नास्ति। अस्तु। अहं पठामि महोदय। हाँ, पठ्यताम्। शिवस्य पत्नी उमा, रामस्य पत्नी सीता, अर्जुनस्य पत्नी सुभद्रा, दशरथस्य पत्नी कौशल्या, कृष्णस्य पत्नी कौशल्याः, क्षम्यताम्, गौतमस्य पत्नी अहल्याः, कृष्णस्य पत्नी सत्यभामा। इतोपि हाँ, पृष्ठद्वयम् अनन्तरं हाँ, अस्तु। कुन्त्याः पुत्रः अर्जुनः। कुन्त्याः पुत्रः अर्जुनः। कः पठिष्यति? लक्ष्मी पठतु। लक्ष्मी अस्ति? आं महोदय। हाँ। आं महोदय। कुन्त्याः पुत्रः अर्जुनः। महोदय, अग्रे पुत्रस्य नाम अहं न जानामि। हाँ हाँ, नकुल सहदेव। नहीं, षष्ठी विभक्त्या एव प्रयोगः कर्तव्यः तत्र। एवमेव केवलमेव षष्ठी विभक्त्या एव पाठः कर्तव्यः। अस्तु महोदय। कुन्त्याः, माद्र्याः, पार्वत्याः, केकय्याः, स्वात्याः, अश्विन्याः, माधुर्याः, केतक्याः, चिन्मय्याः, म्याक्ष्याः। अत्र कुन्त्याः तु अर्जुनः वर्तते। माद्र्याः पुत्रः कः वर्तते आशीषः? नकुल सहदेव। नकुल सहदेव माद्र्याः पुत्रः। पार्वत्याः तु जानन्ति एव सर्वे। पार्वत्याः पुत्रः कः? हाँ, कैकेय्याः कैकेय्याः लक्ष्मणः नास्ति, भरतः न। सुमित्रायाः। आं महोदय, भरतः अस्ति, सुमित्रा अस्ति। एवं शोभनम्। गान्धार्याः पुत्रः दुर्योधनः। गान्धार्याः पुत्रः दुर्योधनः। पश्यन्तु, अत्र पुराणानाम् अपि ज्ञानम् आवश्यकं वर्तते। हाँ, स्वाति इत्यस्य षष्ठी विभक्तौ किं रूपं भवति? स्वात्याः। अश्विनी। हाँ, पठतु देवेशः।
अश्विन्याः आमां स्वात्याः अश्विन्याः माधुर्याः केतक्याः चिन्मयाः लीलाक्ष्याः। भवान् यदा वदति तदा कस्य स्वरः गुञ्जायमानो भवति देवेशः? हार्मोनियं वर्तते। अस्तु, तर्हि एक कः वादयति? भ्रातः अस्ति। अस्तु, तर्हि एकं गीतं चिन्तयतु। तृतीयवर्षे। एकं गीतं चिन्तयतु, अनन्तरम् एकं गीतं गास्यति। एतदनन्तरं माद्र्याः पुत्रः नकुलः, अनन्तरं माइक ऑफ करोतु सम्यक्। माद्र्याः पुत्रः नकुलः। साधना पठ्यताम्। आं महोदय। माद्र्याः पुत्रः नकुलः, कुन्त्याः पुत्रः अर्जुनः, पार्वत्याः पुत्रः गणेशः, कैकेय्याः पुत्रः भरतः, गान्धार्याः पुत्रः दुर्योधनः। इतोपि मन्दोदर्याः मेघनादः। मन्दोदर्याः पुत्रः मेघनादः। इतोपि कः वर्तते पठितुम् इच्छति? अद्य अंकिता नास्ति मन्ये न? नास्ति। अस्तु, तर्हि पुल्लिङ्गे स्त्रीलिङ्गे षष्ठी विभक्तौ किं रूपं भवति? वयं तु ज्ञातवन्तः सम्यक् रूपेण। किम्? अद्य अत्रैव पाठस्य विरामो भवतु। जो मैं पढ़ा रहा हूँ उसको उत्तर पुस्तिका में कौन कौन लिखता है? जरा हाथ उठाओ। कोई नहीं लिखता है। संस्कृत संभाषण पाठ्य बिंदवः कोऽपि किन्तु अग्रिमे यदा प्रथम दिनस्य गौरव महोदयः यदा प्रथम दिनस्य मम ध्वनिः श्रूयते? हाँ, ध्वनिः श्रूयते। संस्कृत संभाषणस्य यत् 10 दिवसात्मकं यत् संभाषण शिबिरस्य ये बिन्दवः सन्ति, प्रथम दिनस्य बिन्दूनां यदा पाठः संपूर्णं भविष्यति तदा एकं लघुपरीक्षा भविष्यति। फलितं सत्यमेव। हाँ, यतोहि अस्माकं समय महत्वपूर्ण समय अत्र गच्छति। महत्वपूर्णः समयः अत्र गच्छति। किं गौरवजी? आं, विशेषतः एव कालः अस्ति महोदय। हाँ, व्यस्तः कालः वर्तते। अहमपि तावत् भवन्तः एवं न चिन्तयन्तु मम पार्श्वे किमपि कार्यं नास्ति। कार्यम् अस्ति। एवं कदापि न चिन्तनीयं यत् रामसेवक महोदयस्य पार्श्वे तु किमपि कार्यम् एव नास्ति। ते सर्वदा किमपि ऑनलाइन पाठ्यक्रमः नीत्वा उपस्थिताः भवन्ति। कार्यम् अस्ति। समेषां छात्राणाम् इदं सौभाग्यम् अस्ति यद् भवन्तः अत्र किमपि नीत्वा आगच्छन्ति। नो चेत् अहं तु अत्र साक्षात् वदामि यत् मम मनसि इदं न भवति यत् प्रतिदिनं कक्षा भवेत्। यतोहि समयः कस्यापि पार्श्वे नास्ति। यदि अस्याः कक्षायाः सम्यक् उपयोगः अस्माभिः न क्रियते तर्हि अस्माकमेव हानिः अस्ति। हाँ,
किन्तु अत्र पञ्चषड् छात्राः एव मन्ये गाम्भीर्य रूपेण कक्षां स्वीकुर्वन्ति, गाम्भीर्येण स्वीकुर्वन्ति, अन्ये तथा न स्वीकुर्वन्ति। तर्हि चिन्ता नास्ति। परीक्षा आवश्यकी अस्ति, परीक्षा आवश्यकी वर्तते। पूर्णं यदा पाठ्यक्रमः भविता जी, तस्य कृते सर्वे सज्जाः भवन्तु। प्रथमदिनस्य पाठ्यक्रमः यत् वर्तते सम्भाषणबिन्दवः ते लिखित्वा स्वपार्श्वे स्थापयन्तु। परीक्षकः आगच्छति, अहं न भवामि, गौरवमहोदयः अपि न भविष्यति, परीक्षकः अन्यः कोऽपि भविष्यति। हाँ, वदन्तु। शीघ्रं प्रच्छयति कि अस्य अनुवादं करोतु। हाँ, शीघ्रं तत्र समयः निर्धारितो उत्तरः भविष्यति। देयः भवति, उत्तरं देयम्। अस्तु, तर्हि देवेशस्य किमपि गीतं श्रुत्वा विरमामः। गुरुजी। आं महोदय। हाँ, देवेश। आम् महोदय, अद्य अहं एकं भजनं श्रावयामि। पूर्णेन्दु सुन्दरमुखा परं किमपिता बहुशोभनं, बहुशोभनं। सम्यक् देवेशः। भवान् तु सर्वगुणसम्पन्नो वर्तते। अस्तु,
तर्हि शान्तिमन्त्रेण समापयामः। लक्ष्मी। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। अस्तु, नमो नमः सर्वेभ्यः। शुभरात्रि। गुरुजी। सर्वेभ्यो नमो नमः। इतोपि अस्ति? शुभरात्रि महोदय। हाँ, अस्ति किञ्चित्? सर्वेभ्यो नमो नमः। इतोपि किञ्चित् वर्तते किं वक्तुम्? अद्य तु मम मदीया अन्तर्जालीया समस्या अस्ति। ओ, सम्यक् रूपेण तत्र गीतमपि श्रोतुं न अहं शक्तवान्। अरे देवेश महोदय, निवेदनम् इदमस्ति यत् एकस्मिन् दिवसे भवतः गीतम् अहं श्रोता अस्मि, अग्रे यदा कदापि अवसरः लभ्यते। देवेश जी, बहु सम्यक् गीतमपि आसीत्, गायति अपि बहु सम्यक् एव। तस्य उपस्थितिः प्रतिदिनं भविष्यति। यदा भवान् कथयिष्यति तदा एव सः गास्यति। सम्यक्। आमां महोदय। हाँ, अस्तु। धन्यवादः। हाँ। अद्य समस्या अस्तु।